ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 62तमः पाठः अथवा 62 पाठः गतपाठः प्रवृत्तः। अत्र अस्माभिः सर्वादौ तावत् विश्वग्देवयोश्च टेरद्रञ्च तावप्रत्यये इति सूत्रसम्बद्धाः विचाराः, किञ्च अदसोसेर्दादुदोमः इति सूत्रसम्बद्धाः विचाराः कृताः क्रियमाणाश्च वर्तन्ते। विशिष्य तत्र अदसोसेर्दादुदोमः इत्यत्र द्वितीयमतं पुरस्कृत्य यः सूत्रार्थः विहितः तत्र अन्त्यबाधे सदेशस्य इति अलोन्त्यपरिभाषायाः प्रवृत्तिः आदौ स्थानषष्ठीं पुरस्कृत्य, नाम अदसोसेर्दादुदोमः इत्यत्र अदसः इति स्थानषष्ठीं पुरस्कृत्य अलोन्त्यपरिभाषायाः अप्राप्तिः दर्शिता। तदनन्तरम् अस्तु अन्त्यबाधे सति अन्त्यसदेशस्य स्थाने कार्यं भवतु इति परिभाषामाश्रित्य परस्य एव मुत्वं कथयतां मते अदमुयङ् इति रूपं भवति इत्यत्र अन्त्यपाधे अन्त्यसदेशस्य इत्यत्र णोनः इत्यस्य प्रवृत्तिः णी धातोः सन्दर्भे एव प्रवर्तेत, णम प्रह्वत्वे इति धातोः सन्दर्भे न प्रवर्तेत इति पूर्वपक्षिणा यदा क्षिप्तं तस्य समाधानं विगतपाठे यत् आरब्धं तत्र वार्तिकस्य अर्थविवरणकथनपूर्वकम् अस्माभिः उपसंहृतम्। अदमुयम् इति रूपं विगतपाठे एव साधितमासीत्, परन्तु गतपाठे तस्य पुनः किञ्चित् अवशिष्टः यः विचारः आसीत् तत्सम्बद्धः सः तत्र उपसंहृतः। विशिष्य ततः परं तृतीयं मतम् अदसोसेर्दादुदोमः इत्यस्य प्रवृत्त्यर्थं पठितं यत् अदसशब्दः तादृशः अपेक्षितः यस्य सकारस्य स्थाने अकारादेशः जातः भवति। तत्र अहसेः अर्थात् सकारस्य स्थाने यस्य सः असिः तादृशस्य असेः इति व्याख्यानात् त्यदाद्यत्वविषये एव मुत्वं भवति, नान्यत्र इति अदद्र्यच् इत्यत्र मत्वत्वे न भवत एव इति तृतीयः पक्षः। एतच्च पक्षत्रयं भाष्ये अपि उक्तं वर्तते। भाष्यस्य एव श्लोकः तत्र आनीय उपस्थापितः। अदसोद्रेः प्रथममुत्वं केचिदिच्छन्ति लत्ववत्, केचिदन्त्यसदेशस्य नेत्येके सेर्हि दृश्यते इति। ततः विश्वग्देव्योश्च टेरद्रञ्च तावप्रत्यये इति सूत्रस्थदलप्रयोजनचर्चा आरब्धा। सर्वादौ तत्र विश्वग्देवयोः इति कुतः उच्यते इति तत्र
दलप्रयोजनं पृष्टं। यदि विश्वग्देवयोः इति नोच्येत तर्हि यः विश्वग्देवभिन्नः यः कोऽपि शब्दः अञ्चुधातोः पूर्वं यदि भविष्यति तस्यापि अद्र्यादेशापत्तिः भविष्यति, अनिष्टापत्तिः। अश्वाचि इति न किमपि अश्द्र्यचि अत्रापि अन्त्यस्य वकारस्य अद्र्यादेशे सति अनिष्टं रूपं भवति स्म। अपेक्षितं तु अश्वाचि इत्येव। अतः अत्र अश्व इति पूर्वपदत्वेन श्रूयते इति कृत्वा सः विश्वग्देवशब्दभिन्नः, अतः अत्र अद्र्यादेशो न भवति इति। ततः अञ्चतौ इति कुतः उक्तम् इत्यस्य स्पष्टीकरणं कथयता मूले उक्तं विश्वग्युक्। अत्र अञ्चधातुः परतः नास्ति, अप्रत्ययः अञ्चधातुः, अप्रत्ययान्तः अञ्चधातुः परतः नास्ति। अत्र तु अप्रत्ययान्तः युज् धातुः परतः वर्तते, परन्तु सः नैवात्र परिगणयिष्यते। ततः तत्र अप्रत्यये किम् इति, नाम सः धातुः अप्रत्ययान्तः एव अपेक्षितः। कः? अञ्चधातुः, नाम तस्मात् परतः यः क्विप् क्विन् इति इत्यादिः अथवा एतत् सदृशः कश्चन प्रत्ययः आगतः वर्तते, तर्हि तस्य लोपः एव अपेक्षितः इति तत्र पठितं। यतोहि विश्वगञ्चनम् इत्यत्र तु अञ्चुधातुः परतः अस्ति इति सत्यं, परन्तु तत्र तन्नाम सः धातुः अप्रत्ययान्तः नास्ति। तस्य अन्ते तु ल्युट् इति प्रत्ययः वर्तते। अतः एव विश्वगञ्चनम् इत्यत्र विश्वकशब्दस्य टीरूपः टिभागः यः वर्तते अकृतस्य अद्र्यादेशो न भवति इति अस्माभिः तत्र पठितम्। सम्यक्। ततः तत्र अस्मिन्नेव क्रमे अस्माभिः कश्चन पूर्वपक्षः श्रुतः, तस्य समाधानम् अद्य पठनीयं वर्तते। नाम एतावता दलप्रयोजनं सामान्येन पठितं, परन्तु ततः अग्रे अपि तत्र आक्षिप्तं यत् भोः उत्तरपदाधिकारे उत्तरपदे यदि अधिकारः अत्र सम्बध्यते एव, अतः अञ्च् इति एतादृशरूपम् उत्तरपदं परतः भवतु, तदा एव अद्रि इति आदेशः भवतु इति उत्तरपदे इति ग्रहणसामर्थ्यात् लभ्यते एव खलु। सम्यक्। अतः अप्रत्ययग्रहणस्य अपेक्षा का? नापेक्षितं खलु। अञ्चरूपम् उत्तरपदं समाप्तम्। एतावता एव उक्ते सति तत्र प्रत्ययत्वापायः, प्रत्ययत्वं नाम अञ्चधातोः अपि परतः प्रत्ययः अपेक्षितः अथवा प्रत्ययान्तम् अञ्चधातोः अपेक्षितम् इति निवृत्तं भवति खलु। उत्तरपदे नाम उत्तरपदत्वेन अञ्च इत्येव अपेक्षितं, न तु अञ्चनम् अथवा तस्मात् कश्चन अन्यः प्रत्ययो वा। एवं खलु। तस्य समाधानमध्ये पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थम् अस्माभिः लक्षिताः। अश्वाचीति अत्र विश्वग्देवयोः सर्वनाम्नश्च अभावात् न अद्र्यादेश इति भावः। अप्रत्यये किं विश्वगञ्जनमिति अत्र अन इति ल्युडादेशस्य श्रूयमाणतया
अञ्चेर् प्रत्ययान्तत्वन्नेति भावः। ननु उत्तरपदाधिकारात् अञ्चुरूपे उत्तरपदे इत्यर्थाद् विश्वगञ्चनमित्यत्र अद्र्यादेशस्याप्रसक्तेः किम् अप्रत्ययग्रहणेन इत्यत आह। अतः कथयति किम् अप्रत्ययग्रहणमिति। इतः अप्रत्ययग्रहणमिति इत्यतः अग्रे इदानीं प्रयोजनं श्रोतव्यं वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे 62तमः पाठः सम्पन्नः। अधुना तावत् प्रकरणस्यास्य 63तमः पाठः अस्माकं क्रमे भवति तत्र आरब्धः। सम्यक्। तत्र तदेव समाधानत्वेन यद् उक्तं तत्र मूले यदुक्तं तत्र इङ्गितं कुर्वन्नस्ति व्याख्याता। अप्रत्ययग्रहणम् इति तेनेति मूले पश्यन्तु। अप्रत्ययग्रहणं ज्ञापयति अन्यत्र धातुग्रहणे तदादिविधिः। नाम एतत् स्थलं विहाय अन्यत्र क्वापि यदि धातुग्रहणं कृतं वर्तते तत्र तदादिविधिः, नाम सः धातुः आदिः वर्तते यस्य तस्य ग्रहणं भवति, नाम तदादिविधिः भवति इति। एवं खलु। तेन अयस्कारः अतः कृकमि इति सः इति समाधानमस्ति, परन्तु इदम् अवगन्तव्यं वर्तते। सम्यक्। किं कथयति व्याख्याता अग्रे इति चेत् पश्यन्तु। अन्यथा अतः कृकमि इत्यत्र, अतः कृकमि कंसकुम्भ इत्यादि सूत्रं पठितं खलु अस्माभिः सन्धिषु। कथयति इत्यत्र नित्यं समासे, ततः प्राक्तनं सूत्रमपि पठितं खलु, तत्र स्मृतं खलु नित्यं तत्रैव सूत्रं नित्यं समासेनुत्तरपदस्थस्य। कथयति इत्यतः अनुवृत्तसमासग्रहणेन, ततः समासे इति अनुवर्तते खलु, उत्तरपदाक्षेपात् एवं खलु। नाम उत्तरपदस्य आक्षेपः, नाम उत्तरपदस्य तत्र सम्प्राप्तिः, नाम अर्थापत्तिः, अर्थस्य प्राप्तिः तत्र आक्षेपात् लभ्यते एव खलु समासग्रहणेन। यतोहि समासे पूर्वपदमेकं भवति, उत्तरपदं च एकं भवति। एवं खलु कथयति। कृ धातुरूपे उत्तरपदे, नाम तत्र कृ कमि इत्यादयः अन्येपि धातवः तत्र परिगणिताः वर्तन्ते। तादृशे तत्र उत्तरपदे परतः। एवं खलु कथयति इत्यर्थलाभात्, नाम एतादृशस्य अर्थस्य सम्प्राप्त्या अयस्कृत् इत्यत्र एव सत्वं स्यात्। अयस्कृत्, अयस्कार इत्यत्र न स्यात् इत्यर्थः। एवं खलु। तत्र सूत्रं कथमस्ति। अतः कृकमि कंसकुम्भपात्रकुशाकर्णीषु अनव्ययस्य। अयस्कारः, कृ इति धातुः अयस्कारः इति रूपं तत्र साध्यते। तत्र अवधानं कुर्वन्तु। ये परतः अपेक्षिताः, अदन्तात् परतः अपेक्षिताः, तेषु ये परिगणिताः, तेषु केचन कृकमि इति धातुद्वयं च यत् परिगणितं, तत्र कृ धातुमेकम् उदाहरणत्वेन स्वीकृत्य विचारयन्तु। तत्र
समासग्रहणं नाम तत्र अतः कृगम् इत्यस्मात् समासग्रहणम् इति लभ्यते। समासग्रहणादेव उत्तरपदे इति अर्थोऽपि आक्षेपात् लभ्यते। एवं खलु। किञ्च उत्तरपदे इति अधिकारे अयं सत्त्वविधिः नास्ति। सत्त्वविधिः खलु अयं विधिः तु अष्टमाध्यायस्थः वर्तते। तत्रापि अष्टमाध्याये अपि त्रिपादी अस्ति एषा। नाम त्रिपादी अस्ति, सपादसप्ताध्यायी वा अस्ति इति अयं मुख्यः विषयः नास्ति अत्र। परन्तु नाम उत्तरपदे इति अधिकारे नास्ति अयं विषयः। तर्हि तत्र नाम उत्तरपदे इति अर्थः तु लभ्यते। कुतः? तदेव नित्यं समासेनुत्तरपदस्थस्य इत्यस्मात् समासे इत्यस्य अनुवृत्तिः एतत् सूत्रं प्रति अपि आयाति, अनुवर्तनं भवति। समासश्चेत् पूर्वोत्तरपदयोः एव तत्र विषयो भवति। सूत्रे पूर्वपदत्वेन तु अतः नाम तस्य अकारान्तत्वं पूर्वपदस्य अपेक्षितं। परपदत्वेन कृकमि इत्यादयः कृकम्यादयः तत्र परिगणिताः। सम्यक्। कृकम्यादयः ये परिगणिताः तेषु तर्हि कृ इति एतस्य अन्वयः समासे इति यत् आयाति पदं तेन सह भवति। यतोहि कृ इति अपि सप्तम्यन्ते पदे तत्र दृश्यते। समासे इत्यनेन उत्तरपदार्थोऽपि लभ्यते। अतः कृरूपे उत्तरपदे परतः इति अर्थः लभ्यते। तस्मात् नाम कृ इति रूपः प्रत्ययः यदा परतः भवति, क्षन्तव्यं, कृरूपं पदं यदा परतः भवति, एवं खलु, तस्य च तदेव क्विप् वा क्विन् वा इति एतादृशं किमपि सर्वलोपिनं प्रत्ययं विधाय एव प्रत्ययत्वं सम्पद्यते। यथा अमुमुयङ् इत्यादिषु अञ्चधातोः अस्माभिः पदत्वं सम्पाद्यते क्विनादिप्रत्ययं विधाय। एवं खलु। ततः प्रकृतेपि नाम उत्तरपदे कृ इति धातौ परतः अथवा कृरूपे उत्तरपदे परतः इति अर्थः लभ्येत। तस्मात् प्रकृतसूत्रेण नाम तदेव अतः कृगमि इत्यनेन सूत्रेण यत्र कृरूपः धातुः परतः वर्तते, कृरूपं पदं परतः वर्तते, तस्य पदत्वं च तदेव कृतप्रत्ययेन केनचित् क्विपा वा क्विना वा तत्रैव सत्त्वं भविष्यति। अतः तदेव उक्तम् इत्यर्थलाभात् अयस्कृत् इत्यत्र एव सत्त्वं स्यात्। अत्र अयः एतस्मात् परतः नाम अयस्कृत् इति समस्तपदे अयः नाम इतः नाम समासादपि प्राक्तनस्थितौ अयः इत्यस्मात् परतः तत्र कृद् इति केवलः केवलं धातुरूपं पदम् अस्ति। इदानीमत्र भवतां शङ्का जायेत, कथमेवं भवान् वदति? धातुरूपमेव पदं तत् कुतः वर्तते? तत्र तु कृ इति न दृश्यते खलु। नाम क्षन्तव्यं, सूत्रे कृत् इति न खलु दृश्यते। तत्र तु केवलः कृ इति पठितः। अतः शुद्धः कृ रूपः एव यत्र दृश्यते सः कुतः न गृह्यते? एवं खलु। इत्यत् कृद् इत्यत्र क्विपि परतः यः कृद् इति दृश्यते अथवा कृत् इति दृश्यते सः तुक् अस्ति। सः तुक् अपि पूर्वम् अस्माभिः ह्रस्वस्य तुक् इत्यत्र पठितः। यः दृश्यते सः न प्रत्ययः, सः तु आगमः वर्तते भोः। एवं खलु। सः च
तत्र कृ इति धातोः अवयवः वर्तते, तस्मात् पृथक् नास्ति। प्रत्ययः तु अवयवः न भवति, आगमः अवयवः भवति। यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इत्यनेन। एवं खलु। अतः प्रकृते तत्र तन्नाम अयस्कृत् इत्यत्र परतः धातुः एव, नाम कृधातुः एव अस्ति इत्येव चिन्तयतु। दकारस्तु तस्य अवयवभूतः वर्तते। अपि च एतादृशकृरूपे कृरूपे पदे परतः एव तत्र सत्वं स्यात्। तदेव कथति अयस्कारः इत्यत्र न स्यात्, परन्तु अयस्कारः इत्यत्र न भविष्यति। कुतः? अयः करोति इति अयस्कारः, यथा कुम्भं करोति इति कुम्भकारः। कर्मण्यण इत्यनेन कुम्भ इति कर्मणि सति कृधातोः अण इति प्रत्ययो भवति। अयः कृ अ धातोः यः स्वरः तस्य वृद्धिः भवति। अयः क आर अ, अयः कार, तदनन्तरम् अतः कृगमि इत्यनेन सत्वं भवति, अयस्कारः इति रूपं सिद्ध्यति। परन्तु समासे इति पदानुवर्तनवशात् उत्तरपदे इति लाभे, नाम आक्षेपात् इति अर्थलाभे सति तत्र उत्तरपदत्वेन विद्यमानः कृधातुः एव गृह्येत, न तु प्रत्ययान्तः कृधातुः गृह्येत। तस्मात् कार इति परतः तत्र अयः इत्यत्र विद्यमानस्य विसर्गस्य सत्वं न स्यात्। अपेक्षितं तु सत्वं तत्रापि। तर्हि कथं तत्र सत्वं कर्तव्यं, नाम तत्र प्रत्ययान्तस्यापि सत्वं भवतु इति, एतत् कथं तत्र निर्वाह्यम् इति चेत् तत्र विद्यमानं सत्वं निर्वाह्यते अस्माकं प्रकृते। विश्वग्देवयोश्च टेरद्रिञ्च तावप्रत्यये इत्यत्र अप्रत्यये इति ग्रहणेन, यतोहि तत्र उत्तरपदे इति अधिकारो वर्तते। अतः तत्र अञ्चूरूपे उत्तरपदे इत्यस्य अर्थः तु उत्तरपदे इति अधिकारवशादेव लभ्यते खलु, वा न वा? तर्हि अप्रत्यये इत्यस्य ग्रहणस्य अपेक्षा का इति तत्र उच्यते। सत्यम् अत्र तथा अपेक्षा नास्ति, अत्र व्यर्थं सत् इदं पदम् अन्यत्र प्रत्ययान्तस्यापि ग्रहणं भवतु, तदादिविधिः भवतु, अन्यत्र धातुग्रहणे तदादिविधिः भवतु। नाम यथा कार इत्यत्र तत्र घयन् अणादेः ग्रहणं भवतु इति। एतदर्थं तत्र प्रत्ययग्रहणं यत् कृतं वर्तते तेन अन्यत्र नाम तदेव उत्तरपदे इति अधिकारात् अन्यत्र इति भावः। एवं खलु। तेन अयस्कारः इति सिद्ध्यति। मूले उक्तञ्च अतः कृकमि इति सः इति अयं कश्चन विशेषः अत्र वर्तते। सम्यक्। एतावता तत्र अहं चिन्तयामि यत् विश्वग्देवयोश्च टेरद्रिञ्च तावप्रत्यये इति सूत्रस्थः विचारः अपि उपसंहृतिं गतः। एवं खलु। पश्यामः अग्रे यदि अस्य स्मरणं भविष्यति तर्हि मूले वक्ष्यते, अन्यथा सद्यः एतावद् भवतु।
इदानीं वयम् अग्रे प्रविशामः। अग्रे अन्यः कश्चन चकारान्तः शब्दः अस्ति उच्यमानः, सः पठनीयः। व्याख्याता इङ्गितं करोति उदङ् इति। मूले उदङ् उदञ्चौ उदञ्चः इत्युक्तं खलु। तस्य मूलतः सिद्धिं कथयन्नस्ति। किं कथयति पश्यन्तु। उत् अञ्चति इति विग्रहे क्विन्नादिरिति भावः इति। तद् क्विन् इत्यादिः कश्चन प्रत्ययः, नाम तद् अञ्चधातुः अस्ति तर्हि क्विन् इत्यादि प्रत्ययो भवति। क्विन् आदिना नाम तस्य नकारस्य लोपः अपि अनिदितां हलोपधायाः ङिति इत्यनेन उदच् इति लभ्यते, एवं खलु। ततः नुम् भवति, नाम सुप्रत्यये परतः नुम् भवति। उगितिचाम सर्वनामस्थाने धातोः उदनच् सु हल्ङ्यादिना सोर्लोपः भवति। संयोगान्तस्य लोपः इत्यनेन च चकारस्य लोपः भवति उदन् इति। तदनन्तरं क्विन् प्रत्ययस्य कुः इत्यनेन उत्वं भवति उदङ् इति, नाम नकारस्य ङकारः श्रूयते, उदङ् इति आयाति। अतः उदङ् उदञ्चौ उदञ्चः, एवं रीत्या प्राङ् प्राञ्चौ प्राञ्चः इति वदेव अत्रापि रूपाणि भवन्ति। सम्यक्। युङ् युञ्चौ युङ् युञ्जौ युञ्जः इति अमुमुं तत्र प्राचशब्दस्य रूपं प्रथमविभक्तेः एकवचने प्राङ्, सत्यं सत्यं, प्राङ् प्राञ्चौ प्राञ्चः एवं रीत्या तद्वदेव। अग्रे इतोपि प्राङ् प्राञ्चौ प्राञ्चः इत्यादीनि रूपाणि साधनीयानि सन्ति। तत्र किञ्चित् व्यत्यासः वैलक्षण्यं वा अग्रे द्रक्ष्यामः। भवतु नाम। तर्हि द्वितीयाविभक्तेः एकवचने उदञ्चं, द्विवचने उदञ्चौ कथयति शसादौ अचः इति लोपे प्राप्ते। नाम शसादि परतः अचः इत्यनेन अच् इति धातोः तत्र यस्य नकारस्य लोपः अस्माभिः कृतः, लुप्तनकारात् अञ्चतेः भस्य अकारस्य लोपः स्यात्। नाम अनिदिताम् इत्यस्य प्रवृत्तेः परम् अञ्च इति धातोः यः अकारः यः नाम नकारस्य लोपानन्तरम् अच् इति यः धातुः अवशिष्टः, तस्य अकारस्य लोपः प्राप्तः भवति। केन? अचः इत्यनेन। परन्तु उद इत्यस्मात् परतः यदा अञ्च इति श्रूयमाणः वर्तते तत्र तु लोपः न स्यात्, एवं खलु। तदर्थं नाम तत्र अन्यदेव कार्यम् अपेक्षितं वर्तते, तदर्थं तत्र सूत्रम् आरभ्यते इति भावः। तच्च सूत्रं भवति एवम् उदयेत् इति। तत्र अस्मिन् सूत्रे उदः इति एकं पदं भवति, ईत् इति च द्वितीयं पदं भवति। उदः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। ईत् इति तु प्रथमान्तं भवति, प्रथमा विभक्तेः एकवचनान्तं भवति। सम्यक्। द्विपदम् इदं सूत्रम् आहत्य अत्र द्वे पदे स्तः। सम्यक्। व्याख्याता कथयति अचः इति सूत्रम् अनुवर्तते, तस्य अनुवृत्तिः अत्र भवति। अग्रे कथयति अल्लोप इत्यतः अत इति च। अल्लोप नाम अल्लोपो नः इत्यस्मात् अत् इत्यस्य अनुवर्तनं भवति। क्वचिदेकदेशोऽप्यनुवर्तते इति अल्लोपः इत्यस्मात् अत् इति, अतः लोपः अल्लोपः इति खलु तत्र, अतः अत् इति अनुवर्तते। अग्रे कथयति भस्य इत्यधिकृतं, भस्याधिकारे इदं वर्तते,
आभीयम् इदं वर्तते। आभीयमपि अस्ति, भम् अपि अस्ति। आभीयं तदा वक्तव्यं यदि असिद्धपदत्राभात् इत्यतः अग्रे परिगणनपरिधिः पुरतः संस्थाप्यते। अस्तु, ततः सूत्रार्थः तदेव कथयन्नस्ति व्याख्याता, तदाह उच्छब्दादित्यादिना इति। मूले पश्यन्तु, उच्छब्दात् अर्थात् उद् इति दकारान्तः यः वर्तते तस्मात् तत्र नाम उच्छब्दात् परस्य लुप्तनकारस्य यस्य नकारस्य लोपः जातः भवति, कस्य? अञ्चतेः, नाम सः कः? अञ्चधातुः। भस्य भसंज्ञा अपि अपेक्षिता, कस्य? उद् इत्यस्य, नैव अञ्च इत्यस्य, अच् इत्यस्य लुप्तनकारस्य भत्वमपि अपेक्षितम्। ईत् स्यात्, ईत्वं भवति इति। सम्यक्। ततः तत्र का स्थितिः आसीत्? उद् अच् अस् अर्थात् शसः अस्, यतोहि द्वितीया बहुवचने खलु अस्माभिः विचिन्त्यमानं वर्तते। अतः तत्र अच् इत्यस्य यः अकारः वर्तते तस्य स्थाने ईत् इति आदेशः, ईत् इत्यत्र च तप्रकरणं वर्तते। अतः तत्र उद् ईच इति लभ्यते। उद् ईच इत्यवस्थायाम् उदीच अस्, उदीचस् सस्य ऋत्वे विसर्गे सति उदीचः इति प्रयोगः तत्र सिद्धो भवति। एवं खलु। ततः तत्र द्विवचने नाम द्वितीयाविभक्तिः सम्पन्ना, तृतीयाविभक्तेः एकवचने अथवा ततः आरभ्य अग्रे तत्र यत्र यत्र भसंज्ञा अस्ति अर्थात् अजादौ विभक्तौ परतः भत्वं लप्स्यते, तत्र तत्र ईत्वम्, अच इत्यस्य अकारस्य ईत्वं, यत्र यत्र भसंज्ञा नास्ति तत्र तत्र उदच् इति शब्दस्य चकारस्य कुत्वं जष्ट्वम् इत्यादिकं यथा यथं प्रवर्त्स्यति। सम्बोधनं नोक्तं, हे उदङ्, हे उदञ्चौ, हे उदञ्चः, एवं तत्र ज्ञातव्यम्। एवं खलु। तर्हि तत्र द्वितीया उक्ता एव, तृतीया उदीचा उदग्भ्याम् उदग्भिः, चतुर्थी उदीचे उदग्भ्याम् उदग्भ्यः, पञ्चमी उदीचः उदग्भ्याम् उदग्भ्यः, षष्ठी उदीचः उदीचोः उदीचां, सप्तमी उदीचि उदीचोः उदक्षू इति। इमानि रूपाणि भवन्ति। ईत्वं विशेषः, अन्यत्तु प्रायः अस्माभिः प्राञ्च इति वदेव अत्रापि दृष्टं। सम्यक्। इति कश्चन विशेषः अत्र उक्तः। मूले नाम सर्वोपि उक्तमेव वर्तते इति, सर्वमपि उक्तमेव वर्तते इति कृत्वा उदीचः उदीचा उदग्भ्याम् इति उक्त्वा अत्रत्यः विशेषः समापितः। इदानीम् अग्रे तत्र सूत्रान्तरं पठनीयं वर्तते। सम्यङ् सम्यञ्चौ सम्यञ्चः समीचः इत्यादीनां रूपाणां सिद्ध्यर्थम्। एवं खलु। किं तत् सूत्रान्तरम् इति चेत् अथवा अग्रिमं सूत्रम् इति चेत् तत्र अवधानं कर्तव्यम्। तत्र समः समी इत्यस्ति। तत्र उदञ्च इति अस्माभिः पठितं खलु। तस्य अर्थविषये अपि तत्र चर्चा अपेक्षिता भवति। नाम तस्य अर्थः कः इति चेत् तदेव ऊर्ध्वं प्रति गतिमान् यः भवति
उदङ् इति वक्तुं शक्यते। सम्यङ् इति अग्रे साधनीयम् अस्माभिः। सम्यक्तया गतिमान् यः भवति, यतोहि अञ्चु गतिपूजनयोः इत्युक्तम्। अथवा विशेषप्रयोगस्तु तत्र भवेत् द्रष्टव्यः, अथवा कोशेषु अर्थान्तराणि अपि द्रष्टुं शक्यन्ते। अस्तु, तदेव कथयति व्याख्याता। सम् अञ्चति इति विग्रहे क्विन्नादि नाम क्विन्नादि पूर्ववत्, अर्थात् सम् अञ्च, अञ्चु इति भवति, सः उदित सम् अञ्च। सम्यक्। अनिदितां हलुपधायाः हलुपधायाः ङिति इत्यनेन अञ्च इत्यत्र नकारलोपः। सम् इति प्रादिः अस्ति अत्र, अथवा उपसर्गः अञ्चक्रियायोगे, अत्र अञ्च इति क्रियायोगे उपसर्गत्वमपि अस्य वक्तुं शक्यते। अस्तु, सम् अच्, सम्यक्। सुप्रत्ययः नुम्, ततश्च तत्र सम् अन् च सु, यतोहि अच् इत्यत्र खलु नुम्, सोर्लोपः चकारस्य लोपः। सम् अन् एतावत् लब्धं खलु। तत्र समः समि इति सूत्रम् आरब्धं खलु, तत्र कथयति नाम सम् अन् इति स्थितिः भवतु। सद्यः इतः अग्रे सूत्रं पश्यामः। तत्र समः इति षष्ठ्यन्तं पदं भवति, समि इति सप्तम्यन्तं न प्रथमान्तमेव भवति, परन्तु प्रथमा तत्र लुप्ता वर्तते, तस्याः श्रवणं न जायते सौत्रत्वात् अथवा नपुंसकत्वात्, अथवा सुपांसुलुक्पूर्वसवर्णाच्छयाटाटयजालः इत्यनेन तस्य लुक् प्रथमान्तो नाम समिः इत्येव तत्र वर्तते वस्तुतः। पुल्लिङ्गत्वेन यदि व्यवहारः कर्तव्यः, वस्तुतः समि इति इकारान्तः तत्र अपेक्षितः वस्तुतः इति वक्तव्यं मया। भवतु, कथयति अञ्चतावप्रत्यये इति अनुवर्तते। कुतः? विश्वग्देवयोश्चटेरद्र्यञ्चतावप्रत्यये इत्यतः अञ्चतौ अप्रत्यये इत्यनयोः अनुवर्तनं भवति। षाष्ठम् इदमपि सूत्रम् उद ईत् इति इत्यपि षाष्ठमेव सूत्रं भवति, परन्तु तद् अग्रे वर्तते, एतत्तु पृष्ठे अस्ति तृतीये पादे। अस्तु, ततः कथयति अग्रे, तदभिप्रेत्य शेषपूर्णेन सूत्रं व्याचष्टे। नाम अञ्चतावप्रत्यये इति अनुवृत्तिं स्वीकृतवान्, ताम् अनुवृत्तिम् अपि स्वीकृत्य शेषपूर्णेन सूत्रं व्याख्याति। व्याचष्टे नाम व्याख्याति। कथं? तत्रापि इङ्गितं करोति। अप्रत्ययेति मूले पश्यन्तु, अप्रत्ययान्ते अञ्चतौ परे समः समिः आदेशः स्यात् इति। एवं खलु, नाम तादृशः अञ्चधातुः यः प्रत्ययान्तो न भवति, तादृशे धातुः परतः सम् इति यः वर्तते, उपसर्गो वा प्रादिर्वा, तस्य स्थाने समि इति आदेशः भवति। तर्हि अस्माकं सविधे का स्थितिः लब्धा वर्तते? सम् अन्, अतः सम् इत्यस्य स्थाने समि इति आदेशः। समि अन् यणं कुर्मः, सम्यन्, क्विन् प्रत्ययस्य कुः नकारस्य कुत्वं सम्यङ् इति रूपं सिद्धं भवति। सम्यक्। तर्हि तत्र प्रथमायां विभक्तौ सम्यङ् सम्यञ्चौ सम्यञ्चः इत्येवं रूपाणि। समीचीनं। सम्बोधने हे सम्यङ् हे सम्यञ्चौ हे सम्यञ्चः। ततः द्वितीयायां सम्यञ्चं सम्यञ्चौ, मूले अपि सम्यङ् सम्यञ्चौ सम्यञ्चः इति दत्तं। तदनन्तरं
द्वितीया विभक्तेः बहुवचनस्य रूपं मूले दृश्यते समीचः इति। तत्र कथयति व्याख्याता अचः इति लोपे चौ इति चौ इति दीर्घः नाम सम् अच् इत्यवस्थायां तत्र नुमागमस्तु न भवति। सम् अच् शस् पूर्वदेव नाम यथा पूर्वमस्माभिः प्रतीचि इत्यादिषु प्रक्रिया पठिता तद्वदेव अत्रापि सम् तत्र आम् सम् इत्यस्य स्थाने समी इति आदेशः जातः अस्ति खलु। समी यतोहि समी इति आदेशः अञ्चतौ परे समी इति आदेशः सम्यक् समी इति आदेशः सर्वत्र भविष्यति। प्रथमाविभक्तेः एकवचनादारभ्य सप्तमीं यावत् सर्वत्र भविष्यति। अतः समी इति आदेशः समी अच् शस् समी अच् अस् इति अत्र स्थितिः भवति। समी अच् अस् इत्यवस्थायाम् अचः इत्यनेन अलोपः समी च अस् तदनन्तरं चौ इत्यनेन समी इत्यत्र यः ह्रस्वः इकारः तस्य दीर्घः ईकारो भवति। एवं खलु। अतः समी च अस् समीचस् सस्य ऋत्वे विसर्गे सति समीचः इति रूपं तत्र सिद्धं भवति। सम्यक्। तत्र अन्यानि रूपाणि नाम तृतीयाविभक्तेः एकं रूपं दत्तवान् अस्ति व्याख्याता समीचा इति। अन्यानि रूपाणि अपि सरलानि एव। समीचा सम्यग्भिः अर्थात् अजादौ परतः एव तत्र अत्वम् ईत्वं च समी इति आदेशस्तु सर्वत्र क्षन्तव्यः। अलोपः दीर्घश्च अजादौ परत एव भवति इति अवधानं कर्तव्यं। चतुर्थी समीचे सम्यग्भ्यः। पंचमी समीचः सम्यग्भ्यः। षष्ठी समीचः समीचोः समीचां। सप्तमी समीचि समीचोः सम्यक्षु एवं रीत्या रूपाणि अत्र बोध्यानि। तर्हि सम्यक्तया गतिमान् यः भवति सः सम्यङ् इति भवति। एकं सम्यक् इति शब्दः श्रूयते सः तु अव्ययर्भूतः शब्दः भवति। अस्तु इत्यपि अत्र स्पष्टम्। अधुना वयम् अग्रिमं शब्दं प्रति गच्छन्तः स्मः। तदर्थम् अग्रिमं सूत्रं पठनीयं वर्तते। सध्र्यञ्चौ इत्यादीनि रूपाणि साधनीयानि। तदर्थं तत्र सूत्रम् अग्रे पठ्यते। आदौ सूत्रं वर्तते एवं सहस्य सध्रिः इति। सहस्य इति षष्ठ्यन्तं भवति। तत्र सध्रिः इति च प्रथमान्तं भवति। सम्यक्। तत्र विश्वग्देवयोश्च टेरद्रञ्चतावप्रत्यये इत्यस्मात् अञ्चतौ अप्रत्यये इति अनुवर्तते। यथा गतसूत्रे अनुवृत्तं तद्वदत्रापि। सूत्रार्थः मूले तु तत्र उक्तम् अप्रत्ययान्ते अञ्चतौ परे नाम शेषपूर्णेन सूत्रार्थः व्याख्याता तत्र कथयति सहस्य सध्रिः स्यात् नाम सः इत्यस्य स्थाने सध्रि इति आदेशो भवति। कः सध्रि स च सर्वादेशः अतः अनेकाल्शित् नाम स च अनेकाल् अतः अनेकाल्शित् सर्वस्य इति परिभाषाबलात् समग्रस्यापि सः इत्यस्य स्थाने भविष्यति। एवं खलु। कथयति सहस्य सध्रिः स्यात् अप्रत्ययान्ते अञ्चतौ परे नाम तादृशः अञ्चधातुः परतः अपेक्षितः अप्रत्ययान्तः।
नाम अञ्चतः तु परतः अपेक्षितः यस्य अन्ते प्रत्ययो न भवति कथयति इति व्याख्यानं सुगमत्वात् उपेक्षितं मूले मूले नाम इदं व्याख्यानं सरलमेव अस्ति भोः अत्र किमपि विस्तरेण वक्तव्यमिति नास्ति अतः उपेक्षितं तस्य उपेक्षा कृता एवं खलु ततः रूपं साधितं किं सध्र्यं कथयति सः अञ्चतिति विग्रहे क्विन्नादिपूर्ववत् नाम तदेव सः अञ्च क्विन् पुनः सर्वलोपः अदिजां हरबुधः याः इत्यनेन नलोपश्च सः अच् सु ततश्च सः इत्यस्य स्थाने सध्री इति आदेशः सध्री अच् सु नुमागमः सध्री अन् सु अत्र भत्तु अस्ति अतः कृत्वा अलोपः न भवति परन्तु यण् भवति सध्र्यन् च सु सोर्लोपः हल्ङ्यादिना चकारस्य लोपः केन संयोगान्तस्य लोपः इत्यनेन नकारस्य कुन् प्रत्ययस्य कुः इत्यनेन कुत्वे सति सध्र्यं सध्रि अङ् नकारत्वं लभ्यते तत्र कथयति व्याख्याता सहस्य सध्र्यादेशे यण् इदानीम् आगत्य यण् सध्री इति आदेशः कर्तव्यः वस्तुतः न्याय्यत्वात् प्रक्रियाक्रमन्याय्यत्वात् अस्तु यणि सति सध्र्यङ् इति प्रयोगः तत्र सिद्धो भवति सम्यक् अग्रे कथयति तर्हि एतावता सध्र्यङ् इति रूपं सिद्धं भवति अग्रे कथयति अन्यानि रूपाणि अत्र नाम अविशेषात् त्यक्तानि परन्तु अन्यानि अस्माभिः तत्र द्रष्टव्यानि द्विवचने सध्र्यञ्चौ सध्र्यञ्चः सर्वाणि रूपाणि पूर्वदेव भविष्यन्ति तत्र शसादौ परतः यत्र अजादिविभक्तिः नाम यत्रत्रापि अजादिः अस्ति परतः विभक्तिः तत्र अचः इत्यनेन अलोपः किञ्च चौ इत्यनेन इकारस्य दीर्घः च इत्येतत् कार्यद्वयं न विस्मर्तव्यं सम्यक् अतः सध्रिञ्चं सध्रिञ्चौ सध्रीचः इति द्वितीया सम्बोधनं तु उक्तमेव किल हे सध्रिङ् हे सध्रिञ्चौ हे सध्रिञ्चः द्वितीया तदनन्तरं तृतीया सध्रीच सध्रिङ्भ्यां सध्र्यग्भिः सध्रीचे सध्र्यग्भ्यां सध्र्यग्भ्यः सध्रीचः सध्र्यग्भ्यां सध्र्यग्भ्यः सध्रीचः सध्र्यग्भ्यां सध्र्यग्भ्यः पंचमी षष्ठी सध्रीचः सध्रीचोः सध्रीचां सप्तमी सध्रीचि सध्रीचोः सध्र्यक्षु साकं यः चलति अस्माभिः सह यः चलति सः सध्र्यङ् भवति यथा अहम् अस्मि मया सह मम मित्रं रामः गच्छन्नस्ति तर्हि अहं वक्तुं शक्नोमि वाक्यप्रयोगं कर्तुं शक्नोमि भवान् मम सध्र्यङ् अस्ति एवं खलु अथवा मया सह द्वौ सध्र्यञ्चौ स्तः अहं सध्रीचा सह गच्छामि एवं किमपि तत्र प्रयोगाः कर्तुं शक्यन्ते इति अयं विशेषः एतत् शब्दविषये भवति अस्मिन् सूत्रे च भवति समीचीनम् अधुना तत्र अग्रे अस्माभिः तिर्यङ् तिर्यञ्चौ तिर्यञ्चः इत्यादीनि रूपाणि साधनीयानि सन्ति तदर्थं तत्र सूत्रस्य अग्रे कस्यचित् अपेक्षा वर्तते तदर्थं तत् सूत्रमग्रे इदानीं पठ्यमानं वर्तते तच्च वर्तते एवं तिरसस्तिर्यलोपे इत्यस्ति तत्र तिरसः इति एकं पदं भवति प्रथमा नैव प्रकृते षष्ठी विभक्तिः भवति षष्ठी विभक्तेः एकवचनं भवति द्वितीयं पदं भवति तिरि
इदं पदं सप्तमी नैव प्रथमान्तमेव वर्तते। तद् व्याख्याता कथयन् अस्ति तिरि इति लुप्तप्रथमाकम् अलोपे इति तृतीयं पदं भवति। इदं तु सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं। सम्यक्। अविद्यमानः नैव नास्ति लोपः यस्य सः अलोपः, एवं खलु। तस्मिन् अलोपे अथवा न विद्यते अचः इति अल्लोपः यस्य सः अल्लोपः इति विवक्ष्यते व्याख्यात्र। भवतु अत्र किं किम् अनुवर्तते तत् पश्यामः। कथयति व्याख्याता अञ्चतावप्रत्यये इत्यनुवर्तते, नाम तस्य अत्र अनुवर्तनम् अस्ति। ततः कथयति न विद्यते अचः, नाम अलोपे इत्यस्य विग्रहं दर्शयन् अस्ति। न विद्यते अचः इति अल्लोपः, न विद्यते अचः इत्यल्लोपः, नाम अचः इत्यनेन यः अल्लोपः विधीयते सः अल्लोपः न विद्यते यस्य सः अलोपः अत्र उच्यते, एवं खलु। तस्मिन् इति विग्रहः, नाम तस्मिन् अलोपे इति भावः, एवं खलु। यतोहि तत्र अच् धातौ अकारः एव भवति मानवः, अतः तत्र अलोपे इत्येव वक्तव्यं। वस्तुतः तप्रकरणस्य अपेक्षा नास्ति। व्याख्यात्रा विग्रहवेलायाम् उक्तं पश्यन्तु, न विद्यते अचः इति अल्लोपः। तप्रकरणं तत्र मुखसुखार्थम् उक्तवान् स्यात्, न क्रियते चेदपि क्लेशो नास्ति। अत एव सूत्रे न कृतम् अलोपे, यतोहि अञ्चधातौ अकारः एव ह्रस्वः वर्तते, तत्र दीर्घो वा अथवा प्लुतो वा नास्ति। अस्तु, तदाह नाम सूत्रार्थः उच्यते। नाम सूत्रार्थं कथयति, किं कथयति पश्यामः। अलुप्तेति मूलं पश्यामः। अलुप्ताकारे अञ्चतौ अप्रत्ययान्ते परे, नाम यस्य अञ्च इति धातोः अकारस्य लोपः न भवति, अञ्चतौ अप्रत्ययान्ते परे, परन्तु सः प्रत्ययान्तः न स्यात् धातुः। सम्यक्। तिरसः तिरि आदेशः भवति, तिरि आदेशः स्यात्, नाम तिरस् इति यद् अव्ययं वर्तते, एवं खलु, तस्य तिरि इति आदेशो भवति। तिरस् इति अव्ययं तत्र गतिविशेषार्थे प्रयुज्यते। तत्र नाम कोशं यदि पश्यामः तर्हि अन्तर्धानम् इत्यपि अर्थो वर्तते, विलुप्तम् इत्यपि अर्थो वर्तते। तिरस्कारः इत्यादि शब्देषु तिरस् इति अव्ययं प्रयुज्यते। भवतु। तर्हि तत्र किं वक्तुम् इष्यते इति चेत्, सूत्रार्थस्तु ज्ञातः खलु। अलुप्ताकारे अञ्चतौ अप्रत्ययान्ते परे तिरसः तिरि इति आदेशः स्यात्। इदानीं रूपसिद्धिः कर्तव्या। प्रथमं रूपं तत्र मूले प्रदत्तं तिर्यङ् इति। तर्हि कथयति व्याख्याता, तस्य विग्रहं कथयति। तिरः अञ्चति इति विग्रहे क्विन्नादि, तिरः नाम तिरस् इति अत्र पूर्वपदत्वेन स्वीकर्तव्यं भवति, उपपदत्वेन, नाम अत्र उपपदसमासः खलु सर्वत्रापि। तिरस् अञ्च क्विन्, ततश्च अनिदितां हलो उपधायाः क्ङिति इत्यनेन न लोपः। तिरस् अच् क्विनः सर्वलोपः भवति। तिरस् अच् सुप्रत्ययः, एवं खलु। प्रकृते
तिरस् इत्यस्य स्थाने तिरि आदेशः। एवं खलु। किञ्च प्रकृते अलोपः अपि नास्ति। कुतः? यतोहि प्रकृते भत्वं नास्ति अञ्च इत्यस्य, अतः अच् इत्यस्य लब्धस्य, अतः अलोपो न भवति। सूत्रे किमुक्तम्? अलुप्ताकारे अञ्चतु अप्रत्ययान्ते इति तत्र अवधानं कर्तव्यं। समीचीनं। ततः का स्थितिः आयात? तिर्स् अच् सु, एवं खलु। क्विन्नादि आदिना नाम तदेव तत्र नुमागमः भविष्यति, सोर्लोपः, सम्यक्। संयोगान्तस्य लोपः इत्यनेन चकारलोपः, क्विन् प्रत्ययस्य कुः इत्यनेन नकारस्य ङकारः पूर्वतः। नूतनं कार्यं किं? तिरस् इत्यस्य स्थाने तिरि इति आदेशः, इकारान्तः अयम् आदेशः। का स्थितिः जाता? तिरि अङ् यण् कथयति व्याख्याता, तिरि आदेशे यण्, तिरि अङ् तिर्यङ् इति तत्र भवति सिद्धं। सम्यक्। ततश्च द्विवचने तिर्यञ्चौ पूर्ववत् रूपं, यथा प्राक्तनानि रूपाणि साधितानि। अत्र नुमादिकं कर्तुम् अवसरः नास्ति। बहुवचने तिर्यञ्चः इति रूपं वर्तते। संबोधने हे तिर्यङ्, हे तिर्यञ्चौ, हे तिर्यञ्चः, एवं खलु। ततश्च बहुवचने तत्र तिरश्चः इति प्रयोगः भवति। सुटि परतः यानि रूपाणि वर्तन्ते तानि तु मूले अपि दत्तानि एव सन्ति। तिर्यङ्, तिर्यञ्चौ, तिर्यञ्चः, तिर्यञ्चन्, तिर्यञ्चौ। सुटि नाम शसादौ परतः अपि कानिचन रूपाणि यत्र यत्र विशेषः वर्तते तानि अपि प्रदत्तानि वर्तन्ते। तेषु तत्र तिरश्चः तदेव कथयन् अस्ति व्याख्याता, शसादौ अचि नाम शसादिः अच् नाम शसादिः विभक्तिः यदा परतः भवति तत्रापि अजादिः यदा परतः भवति तदा भसंज्ञा लभ्यते खलु। कथयति अचः इति अल्लोपसत्वात्, तत्र तु अचः इति प्रवर्त्स्यति एव किल। अतः कथयति तिर्यादेशः, अलोपसत्वात् न तिर्यादेशः, यतोहि अलुप्ताकारे इत्युक्तं तत्र। प्रकृते तु तिरस् अच् शस्, अत्र तु भत्वात् तदेव अचः इत्यनेन लोपः भवति। तिरस् च अस्, अस् अर्थात् शसः अस्। तर्हि तिरस् च अस्, एवं खलु। कथयति सस्यश्चुत्वेन शः इति। तिरस् इत्यत्र यः सकारः वर्तते तस्य श आगच्छति, तर्हि किम् आयाति? तिरश् च अस्, तिरश्चस्। सम्यक्। ततः सस्यरूपे विसर्गे सति तिरश्चस्, तिरश्चः इति रूपं सिद्धं भवति। सम्यक्। एवमेव सर्वत्रापि अजादिषु परतः अवधानं कर्तव्यं। द्वितीया तिर्यञ्चं, क्षन्तव्यः। तृतीया तिरश्चा, एकं रूपं दत्तमस्ति तत्र मूले। तिरश्चा तिर्यग्भ्यां तिर्यग्भिः, सम्यक्, इत्यादि इति कथयन् अस्ति ग्रन्थकारः। नाम अन्यानि अपि रूपाणि तर्हि सरलानि एव प्राग्वदेव च। चतुर्थी तिरश्चे तिर्यग्भ्यां तिर्यग्भ्यः, पंचमी तिरश्चः तिर्यग्भ्यां तिर्यग्भ्यः, षष्ठी तिरश्चः तिरश्चोः तिरश्चां, सप्तमी तिरश्चि तिरश्चोः तिर्यक्षु इति इमानि रूपाणि अत्र भवन्ति सिद्धानि। सम्यक्। इति अस्ति एतत् शब्दगतः विशेषः, एतत् सूत्रगतश्च विशेषः। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः अत्रैव उपसंहर्यते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
एवञ्च हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे एषः तत्र 63तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।